व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके विषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। अन्यः तृतीयाध्यायस्य प्रथमपादस्य पूर्णतः पूर्वदिने संजाता आसीत्। मध्ये तत्र सप्ताहपरिमितः अवकाशोऽपि आसीत्। अद्य तृतीयाध्यायस्य द्वितीयपादस्य प्रारम्भो भवति। तत्र आद्यं सूत्रं वर्तते कर्मण्यण् इति। कर्मण्यण् इति सूत्रविषये आचार्यः तत्र काशिकाकारः एतस्य सूत्रस्य व्याख्यानं विदधाति। त्रिविधं कर्म निवर्त्यं विकार्यं प्राप्त्यं चेत्, अर्थात् कर्म त्रिविधं भवति। निर्वर्त्यम् अर्थात् उत्पाद्यं यद् वर्तते तद् निर्वर्त्यं भवति। विकार्यं यत्र विकृतिः जायते तद् विकार्यं कर्म भवति। यच्च प्राप्यं प्राप्यते अधिगम्यते तादृशं कर्म प्राप्तुं कथ्यते। सर्वत्र कर्मणि उपपदे धातोः अणप्रत्ययः भवति। तत्कर्म निवर्त्यं वा भवेत्, विकार्यं वा भवेत्, प्राप्यं वा भवेत्, यत्किमपि भवेत्, तस्मिन् कर्मणि उपपदे यः कश्चन धातुः तस्मात् धातोः अणप्रत्ययः भवति इति सूत्रार्थः निष्पद्यते। निवर्त्य कर्मणः उदाहरणं कुम्भकारः कुम्भं करोति इति कुम्भकारः, नगरं करोति नगरकारः एवं रूपं वर्तते। एवं तत्र विकार्यं कर्म वर्तते यथा काण्डलावः। काण्डलावः अत्र काण्डल शब्दः वर्तते। अत्र विकार्यस्य इति एवं शरलावः। काण्डं लुनाति इति काण्डलावः, शरं लुनाति इति शरलावः। अत्र विकार्यं भवति। लवणरूपं यत् तत्र यः विकारः सः अत्र भवति। एवं प्राप्यं वेदाध्यायः। वेदान् अधीते या वेदम् अधीते इति वेदाध्यायः। एवं चर्चापारः। चर्चां प्रीणाति पारयति वा चर्चापारः। एवं ग्रामं गच्छति, आदित्यं गच्छति, हिमवन्तं शृणोति इत्यत्र न भवति अनभिधानात्। अत्र ग्रामं गच्छति इत्यत्र गमधातोः अणप्रत्ययस्य विधानं तथा ग्रामं ग्रामगामः आदित्यदृशः एवं रूपेण आदित्यदर्शः एवं रूपं कश्चन प्रयोगः न भवति इति कृत्वा अत्र एतादृशः प्रयोगः न स्वीक्रियन्ते। फलतः अत्र अणप्रत्ययः न भवति। शीलिकामि भक्ष्याचरिभ्योऽणः पूर्वपदि प्रकृतिस्वरत्वं च वक्तव्यम् इति वार्तिकमत्र वर्तते। शीलधातुः, कामधातुः, भक्षधातुः, आङ्कुर्वक्षरधातुः एभ्यः धातुभ्यः तत्र परकर्मणि उपपदे णो प्रत्ययः भवति। पूर्वपदप्रकृतिस्वरत्वं च भवति। यदा मांसशीलः मांसं शीलयति मांसशीलः, एवं तत्र मांसं कामयति मांसकामः, मांसं भक्षति मांसभक्षः, कल्याणम् आचरति इति कल्याणाचारः। अत्र पक्षे स्त्रीत्वमपि वर्तते। मांसशीला मांसकामा मांसभक्षा कल्याणचार इत्यपि निष्पद्यते। एवं अत्र एतस्य तत्र
विचारः वर्तते। अग्रे तत्र वार्तिकं भवति ईक्षशब्दाभ्यां चेति वक्तव्यम्, अर्थात् ईक्षधातोः क्षमधातोः एभ्यः धातुभ्यः अपीडो प्रत्ययः भवति। अजा पूर्वपद प्रति स्वरत्वं च जायते। दोनों सुखम प्रतीक्षा इति सुख प्रतीक्षा, बहुक्षमते इति बहुक्षमः, बहुक्षम स्त्रीविक्षां बहुक्षम इति भवति। स्त्रीविक्षां यतोहि अत्र अकारान्तः टाप् भवति, अतएव अत्र सुखप्रतीक्षा सुखप्रतीक्षा बहुक्षमः बहुक्षमा इति प्रयोगद्वयम् अत्र दत्तं वर्तते। एवं भूतं व्याख्यानं काशिकाग्रन्थकारेण अत्र विहितमस्ति। एतस्मिन् विषये भाष्यकारः तत्र किं विचारयति तस्मिन् सूत्रे तत्र तावत् वयं विचारयामः। कर्मण्यणि इति सूत्रविषये तत्र पूर्वमेव भाष्यकारः कथयति निवर्त्यमान विक्रियमाणे, अर्थात निवर्त्यमानं यत् कर्म वर्तते विक्रियमाणे यत् कर्म वर्तते तस्मिन् कर्मणि पदे धातोः अणप्रत्ययस्य विधानं भवति। अर्थात निर्वर्तं यत् कर्म विकार्यं यत् कर्म वर्तते तत् कर्मणि उपपदे धातोः अणप्रत्ययः इति एतस्य व्याख्यानम्। अतएव कर्मणि निर्वर्त्यमान विक्रियमाण इति वक्तव्यम्। इयमाभूत आदित्यं पश्यति हिमवन्तं शृणोति ग्रामं गच्छति। यतो हि आदित्यं पश्यति हिमवन्तं शृणोति ग्रामं गच्छति, एतानि यानि कर्माणि सन्ति तानि सर्वाणि तत्र व्याप्रकर्माणि सन्ति, न तु निर्वर्त्यमानानि सन्ति न च विक्रियमाणानि सन्ति इति कृत्वा अत्र अणप्रत्ययः न प्रवर्तते इति भाष्यकारस्य कथनं वर्तते। अत्र एतस्मिन् विषये काशिका तत्र कैयटः किमपि नूतनं तत्र प्रस्तौति। सः तत्र हरिकारिकां प्रस्तौति। सः कथयति सती वा विद्यमाना वा प्रकृतिः परिणाम्नि यस्य नाश्रीयते तस्य निर्वर्त्यत्वं प्रचक्षते। सती वा अविद्यमाना वा या प्रकृतिः तत्र विद्यमाना भवतु अविद्यमाना भवतु किन्तु परिणामनी वर्तते, तत्र परिणामः भवति यस्य नाश्रीयते तस्य, यस्य नाश्रीयते, यस्य कर्मणः तत्र किमपि नाश्रीयते इति कृत्वा तत् निर्वर्त्यं कर्म प्रचक्षते। अर्थात यस्य उपादान कारणं नास्ति तन्निर्वर्त्यं वर्तते। यदा संयोगं करोति यस्यापि सदपि उपादान कारणं न विवक्षते तन्निर्वर्त्यं, तत्र उपादान कारणं विवक्षितं न भवति। यस्य नाश्रीयते, यस्य उपादान कारणं नाश्रीयते इत्यर्थः तस्य निर्वर्त्यत्वं प्रचक्षते एवं तत्र विचारः। एवं विकार विषयेपि तत्र कथितं वर्तते प्रकृतिच्छेदसम्भूतं किञ्चित् काष्ठादिभस्वत् किञ्चित् गुणान्तरोत्पत्त्या सुवर्णादिविकारवदिति। एवं प्रकृतिच्छेदसम्भूतं प्रकृत्याः उच्छेदेन यद् भवति कथं काष्ठादिभस्वत्, यथा काष्ठं भस्मं करोति इत्यत्र काष्ठस्य भस्मं यद् वर्तते तद् विकार्यं भवति। किञ्चित् गुणान्तरोत्पत्त्या किंचित गुणान्तरोत्पत्तिरपि जायते, तत्र यद् यानि गुणानि तत्र सन्ति तदपेक्षा किंचित भिन्नाः गुणाः तत्र उत्पद्यन्ते। एवं सुवर्णादिविकारवत् तद् यत् कर्म वर्तते तद् विकार्यं कर्म वर्तते। प्राप्यकर्मविषयेपि हरिकारिका वर्तते क्रियाकृतिविशेषणं सिद्धिर्यत्र न गम्यते दर्शनादनुमानात् तत्प्राप्तिः कथ्यते। क्रियाकृतिविशेषत्वं यत्र विशेषाणां या सिद्धिः सा यत्र न गर्भते न तु दर्शनात् तस्य ज्ञानं भवति न च अनुमानात् तस्य ज्ञानं भवति। तादृशं यत् कर्म तत् प्राप्यं करोति। यथा घटं पश्यत्यत्र शताधिकाः जनाः पश्यन्तु नाम घटं, तत् घटे कश्चन दृष्टवान् घटम् इति घटं दृष्ट्वा तत्र ज्ञानं भवति। तत्र ग्रामं गतवान् अत्र इति कृत्वा सहस्रशः अपि जनाः ग्रामे गच्छन्तु, तत्र एते जनाः ग्रामे आगता इति कृत्वा ग्रामं दृष्ट्वा तस्य प्रतीतिर्न भवति। एवं रूपेण तत्र प्राप्यकरविषये चिन्तनं वर्तते। अग्रे तत्र वार्तिकमस्ति कर्मणि निर्वर्त्यमान विक्रियमाण इति चेद् वेदाध्यायादीनाम् उपसंख्यानम् इति वार्तिकम्। किं तात्पर्यम् एतस्य वार्तिकस्य? कर्मणि निर्वर्त्यमान विक्रियमाण इति चेत् अर्थात् तत् निर्वर्त्यमान कर्म विक्रियमाण कर्म अनयोरेव ग्रहणं चेत् कर्मत्वेन
तर्हि वेदाध्यायादीनि यानि कर्माणि सन्ति तेषां कर्मणां का गतिः स्यात् अर्थात् तेषु कर्मसु उपदेषु सत्सु तत्र धातोः अणप्रत्ययः न स्यात् इति कृत्वा तथा न वक्तव्यम् इत्यर्थः। कर्मण्यनिर्वर्तमानं क्रियमाणम् इति चेत् वेदाध्यायिनाम् उपसंख्यानं कर्तव्यम् अर्थात् तस्य पृथक्तया तेषां ग्रहणं कर्तव्यम् इत्यर्थः। यदा वेदाध्यायः वेदान् अधीते चर्चां पारयति एवं तत्र शमनी पारयति अत्र वेदः स्थितः एव नित्यः वेदः स्थितः एव इति कृत्वा अत्र निवर्त्यत्वं तस्य न वर्तते विक्रियत्वं तत्रापि न वर्तते किन्तु अत्र वेदाध्यायः चर्चापारः शमनीपारः एव रूपे तत्र अणप्रत्ययः दृश्यते इति कृत्वा अत्र अणप्रत्ययः कथं स्यात् इति कृत्वा तथा तादृशः कश्चन उपायः अत्र विचारणीयः वर्तते। यत्र च न युक्तः यत्र च नियुक्तः तत्र चोपसंख्यानं कर्तव्यम्। यत्र नियुक्तः यस्मिन् कर्मणि नियुक्तः वर्तते तत्रापि अणप्रत्ययस्य विषये चिन्तनीयमस्ति। यदा तत्र छत्रं धरति छत्रधारः द्वारं पालयति इति द्वारपालः अत्रापि अणप्रत्ययः यतोहि तस्मिन् कर्मणि छत्रधारणकर्मणि द्वारपालनकर्मणि सः नियुक्तः वर्तते इति कृत्वा तत्रापि अणप्रत्ययस्य उपसंख्यानं करणीयम्। एवं ह्रीग्रहिणीवहिभ्यश्च ह्री धातुः ग्रह धातुः नी धातुः वह धातुः एतेभ्यः अपि धातुभ्यः अणप्रत्ययः कर्मणि उपदे वक्तव्यः। यथा ह्री धातुः भारहारः भारं हरति इति भारहारः ग्रह धातुः कमण्डलुग्राहः कमण्डलं गृह्णाति इति कमण्डलुग्राहः एवमेव णी धातुः उष्टं प्रणयति इति उष्टप्रणयः एवं वह धातु भारं वहति इति भारवः अत्र सर्वत्र अणप्रत्ययः दृश्यते किन्तु अत्र अणप्रत्ययः न भवितुमर्हति यतोहि अत्र अयं तत्र एते ग्रह ह्री ग्रह नी वह धातवः ये सन्ति ते सर्वेपि धातवः एवं भूताः सन्ति येषां कर्म प्राप्यं कर्म भवति न तु निर्वर्त्यमानं भवति न तु विक्रियमाणं भवति फलतः अत्र अणप्रत्ययस्य सिद्धे न भवितुमर्हति इति एतस्य विषये काशिकाकारः किञ्चित् व्याख्याति छत्रधार इति प्रतीकमादाय सः कथयति अत्र वेदाध्यायादिग्रहणेन छत्रधारादीनां ग्रहणं नास्ति प्रकारार्थेन आदिशब्देन सदृशानां शास्त्राध्यायादीनामेव शब्दानां ग्रहणात् तत्प्राप्यमेव न विकार्यं नैधारणात् ऊर्ध्वं छत्रस्य कश्चित् क्रियाकृत विशेषः प्रत्यक्षानुमानपरिच्छेद्योऽस्ति एवं रूपेण एतेषां प्राप्तकर्मत्वेनैव ग्रहणं वर्तते। तेषां ग्रहणं कथमपि न भवितुमर्हेत् चेत् कश्चन तत्र उपायविशेषः न चिन्तनीयः स्यात् इति कृत्वा अत्र एतद्वार्तिकं भगवता भाष्यकारेण किं वा तत्र भाष्यकारेण तु एतद्वार्तिकं व्याख्यातम् उपन्यस्तं च तत्र वार्तिककारेण अग्रे तत्र उच्यते अपरिगणनं वा अर्थात् अत्र या परिगणना अत्र कृता वर्तते कर्मण्यनिवर्तमान विक्रियमाणे चेद्वेदाध्यायसंख्यानम् एवं तत्र यत्र च नियुक्तः त्रिगृहिणी वहिभ्यश्च एतैः वार्तिकैः एते धातवः ये गृहीताः सन्ति यानि यानि कर्माणि यत्र गृहीतानि सन्ति तेषां यत् परिगणनमत्र कृतं वर्तते तत् परिगणनम् आवश्यकं वा अनावश्यकं वा किं वा अत्र वर्तते इति अत्र कश्चन विचारः आयाति। भाष्यकारः अथ च वार्तिककारः अपरिगणनं वा अर्थात् एषा या परिगणना कृता वर्तते सा आवश्यकी नास्ति नार्थः परिगणनेन तर्हि तत्र प्रश्नः भवति कस्मान् न भवति आदित्यं पश्यति हिमन्तं शृणोति ग्रामं गच्छत्र कथं भवति उच्यते अनभिधानात् अत्र आदित्यपूर्वकात् दृशधातोः हिमवत्पूर्वकात् श्रीधातोः ग्रामपूर्वकात् गमधातोः अर्थात् एभ्यः तत्र दर्शनार्थकाः ये धातवः श्रवणार्थकाः ये धातवः गमनार्थकाः ये धातवः तेभ्यः धातुभ्यः कर्मणि उपपदे अत्र
अण् प्रत्ययस्य विधानं कुत्रापि नास्ति। एवं अत्र विचारः एतादृशः समागतः। यतो हि कथं नास्ति अनभिधानात्, अनभिधानं नाम किं, कुत्रापि प्रयोगाभावः। यतो हि वैयाकरणानां कश्चन राद्धान्तः वर्तते यत् प्रयुक्तानाम् अन्वाख्यानां न प्रयुक्तानां। यतो हि एवं भूताः शब्दाः अणप्रत्ययान्तेन कुत्रापि प्रयुक्ताः वर्तन्ते इति कृत्वा एतेषाम् अन्वाख्यानमपि न भवितुमर्हति, न विधानात् इति वार्तिककारस्य अथ च भाष्यकारस्य आशयः। अग्रे तत्र भाष्यकारः अत्र एवम् अत्र अनविधान इति विषये किञ्चित् तत्र प्रदीपकारः अपि विचारयति। नित्यानां शब्दानाम् इदम् अन्वाख्यानमात्रम्, नित्यानां शब्दानाम् इदम् अन्वाख्यानमात्रं वर्तते, न च आदित्यं पश्यति इत्याद्यर्थप्रतिपादनाय आदित्यदर्शादयः शब्दाः लोके प्रयुज्यन्ते इति शास्त्रेण साधुत्वेन नानुशास्यन्ते इत्यर्थः। यदा अस्माभिः पूर्वोक्तम् एतेषां तादृशप्रयोगः प्रयोगो नाम, यतो एतस्मिन् विषये अप्रयुक्तशब्दप्रयोगविषये तत्र सहसान्यैः चिन्तितं वर्तते यत् अहम् एतं शब्दं प्रयुनज्मि इति कृत्वा तस्य शब्दस्य प्रयोगः भवति इति कृत्वा तस्य अन्वाख्यानं करणीयमिति। अस्माभिः प्रयुक्तानां सामान्येन कथितानां शब्दानाम् अन्वाख्यानस्य तत्र शास्त्रीयविचारः न भवति इति तत्र कारणमित्थं वर्तते। शास्त्रे तत्र ऋषभिः प्रयुक्ताः ये शब्दाः सन्ति, अर्थात् ये तत्र लक्षैकचतुष्काः एव वर्तन्ते भूताः ऋषिकल्पाः, तत्र विद्वांसः मुनयः ऋषयः ता एव एवं भूतान् शब्दान् यदा तेषां तत्र प्रयोगं ये कुर्वन्ति तदैव तेषां तथा अन्वाख्यानं भवितुमर्हति। अतएव अत्र कैयटः व्याख्यात् नित्यानां शब्दानाम् इदम् अन्वाख्यानमात्रं न च आदित्यं पश्यति इत्याद्यर्थ प्रतिपादनाय आदित्यदर्शः हिमवत् श्रावः ग्रामगावः एवं भूतानां शब्दानां प्रयोग कुत्रापि नास्ति। अतः शास्त्रेणापि साधुत्वेन तत्र अनुशासनं कर्तुं शक्यते इति अनुविधानस्य आशयः। अकारादनुपपदात् कर्मोपपदो विप्रतिषेधेन, अत्र पुनः एतद् वार्तिकं वर्तते। अकारात् अनुपपदात् कर्मोपपदो विप्रतिषेधेन, अकारात् अनुपपदात् कर्मोपपदो भवति विप्रतिषेधेन, अर्थात् अकारात् अनुपदात् तत्र यः यत्र उपपदं नास्ति एवं भूतः यः धातुः वर्तते तत्रापि यण् प्रत्ययस्य प्राप्तिः भवति, कर्मोपदस्यापि तत्र प्राप्तिर्भवति। अत्र अनुपदस्य अवकाशः भवति पचति, पचः अत्र पचाद्यचिति अच् प्रत्ययः भवति। नन्दिग्रहि पचादिभ्यो लोडिन्यच इति सूत्रेण। तर्हि अत्र अनुपदात् अत्र पचति इति पचः इति प्रयोगः अत्र वर्तते। कर्मोपदस्य अवकाशः कुम्भकारः नगरकारः इति वर्तते। अत्र उभयं प्राप्नोति। ओदनपाचः अत्र पचति इति पचः अत्र पचाद्यचिति इत्यस्य प्राप्तिः वर्तते, एवं भूतकर्मण्य इत्यस्य भवति। तर्हि अत्र कस्य प्रयोगः स्यात्? अत्र नन्दिगुः प्रचादिभ्यो लुडिन्यचः इति सूत्रेण अत्र अच् प्रत्ययः स्यात्, अथवा कर्मण्यण् इति सूत्रेण अत्र अण् प्रत्ययः स्यात्। तो उभयोः सूत्रयोः प्राप्तिः वर्तते। कर्मपदात् अत्र कर्मणि सूत्रेण अण् प्रत्ययस्य प्राप्तिः। एवं पचादिगणे पाठात् नन्दिग्रहि पचादिभ्यो लोडिन्यचः इति सूत्रेण अत्र अच् प्रत्ययस्य प्राप्तिः वर्तते। एतस्मिन् विषये वार्तिककारः कथयति विप्रतिषेधेन, अर्थात् विप्रतिषेधेन अत्र किं भवति? अत्र कर्मणि सूत्रेण अण् प्रत्ययः भवति। अतएव अकारात् अनुपदात् कर्मोपदः विप्रतिषेधेत, अकारात् अनुपदात् कर्मोपदो भवति प्रतिषेधेन। अनुपपदस्य अवकाशः पचति इति पचः, कर्मोपदस्य अवकाशः कुम्भकारः नगरकारः, इह उभयं प्राप्नोति। ओदनं पचति, अत्र ओदनपाचः इति
प्रत्यय तत्र अण प्रत्ययः जायते कर्मोपपदः भवति अत्र विप्रच्छेदः अर्थात् कर्मण्यन् इति सूत्रेण भवति। एवं अनुपदस्य अवकाशः वर्तते विक्षिपः विलिखः इति। अत्र विक्षिपः विलिखः इति अत्र वर्तते अत्र श प्रत्ययः। एवं कर्मोपदस्य अवकाशः वर्तते अत्र स एव अर्थात् कुम्भकारः नगरकारः इति। इह उभयं प्राप्नोति काष्ठं भिनत्ति। अत्र काष्ठं भिनत्ति इत्यत्र प्राप्नोति अर्थात् अत्र श इति प्रत्ययस्य प्राप्तिः वर्तते एतस्य प्राप्तिः वर्तते। अत्र किं भवति अत्र कर्मोपपदः भवति प्रतिषेधः। एव अनुपदस्य अवकाशः जानाति ज्ञः इति भवति। अत्र क प्रत्ययः जायते कर्मोपदस्य अवकाशः भवति तत्र कुम्भकारः नगरकारः अत्र अर्थज्ञः इत्यत्र उभयोः प्राप्तिः भवति। किन्तु अत्र अर्थज्ञः इत्यत्र आत्मनुसर्गे कः इति सूत्रेण कः प्रत्ययस्य विधाने अत्र कर्मोपदः विप्रतिषेधेन भवति इत्यस्य तात्पर्यं वर्तते। अत्र एवं भूतः अत्र विचारः यः सञ्जातः तस्मिन् विषये भाष्यकारः अत्र किञ्चित् भिन्नं चिन्तयति। उच्यते नैषयुक्तः विप्रतिषेधः। अत्र विप्रतिषेधः यः भवतः कथितः सः समुचितः नास्ति, समुचितः नाम तर्कसङ्गतः नास्ति। कथमिति चेत् अनुपपदः तृतीयः, अनुपपदः तृतीयः, अनुपदः तृतीय इत्यस्य तृतीयकोटिरित्यर्थः। तृतीयकोटि तस्य वर्तते, प्रथमाकोटि तस्य नास्ति। णवुल् त्रिजचः, अत्र णवुल् प्रत्ययः भवति, त्रिच प्रत्ययः भवति, अच प्रत्ययः भवति। णवुल् त्रिचौ इति सूत्रेण। एवं नन्दगिरिः प्रसादिभ्यो लुणिन्यचः इति सूत्रेण। एवं एतानि सूत्राणि एते सूत्रे स्तः ताभ्यां तत्र एते प्रत्ययाः भवन्ति। तेषां णः, तेषां तत्र णौ प्रत्ययस्य प्राप्तिः। तस्य कः स यथैव कः णं बाधते एवं कर्मोपदमपि बाधेत। तस्य तेषां णः प्रत्ययः अत्र प्राप्तिः भवति। णः प्रत्ययस्य अत्र ण इत्यस्य द्वितीयकोटित्वेन स्थितिः वर्तते। तस्य कः अत्र क इति तृतीयकोटित्वस्थेन स्थितः णस्य बाधकः क इति भवति तृतीयकोटिस्थितः। सः भवति स यथैव णं बाधते कर्मोपदं बाधेत। सः यः क प्रत्ययः यथैव ण प्रत्ययं बाधते तथैव कर्मोपदम् अण प्रत्ययमपि बाधेत इति अत्र चिन्तनं वर्तते। एतस्य व्याख्यानम् अत्र स्पष्टतया कैयटः करोति। प्राप्तिमात्रस्य बाध्यत्वम् अपेक्ष एतत् उच्यते। प्राप्तिमात्रस्य बाध्यत्वम् अपेक्ष, यस्य प्राप्तिर्भवति तस्य बाध्यत्वमपि जायते इति अपेक्षे तत् कथनं वर्तते। यदा तु प्राप्तिविशेषः अपेक्षते तदा तु येन नाप्राप्ति न्यायात् णस्यैव बाधकः क प्रत्ययः भवति। यदा तु येन प्राप्तौ यो भिरारभ्य स्वस्य बाधको भवति येन तत्र अबाधत्वेन बाधः भवति। अत्र क प्रत्ययः बाधत्वेन प्रत्ययमेव बाधते, न तु कर्मोपदस्य अणः बाधकः भवति। कः पुनः अनयोः प्रत्यययोः विशेषः कः प्रत्ययः यः वर्तते सः ण प्रत्ययमपि बाधते अण प्रत्ययमपि बाधते इत्यर्थः। एवम् अत्र विचारः भवति न कर्मोपदे के सति नित्यसमासः भवति। कर्मोपदे यदा कर्मणि उपपदे अत्र धातोः क प्रत्ययस्य विधानं भवति तदा क प्रत्यये तत्र विहिते सति अत्र समासः यः भवति सः नित्यसमासः भवति। अकर्मोपदे तु विकल्पेन षष्ठी समासः। अकर्मोपदे तु यदा कर्मोपदं नास्ति सामान्यरूपेण तत्रापि समासः भवति, किन्तु तत्र
समासः यः भवति सः वैकल्पिकः भवति। अतः अकर्मपदे तु विकल्पेन षष्ठी समासः भवति इत्यर्थः। उच्यते कर्मोपदोऽपि तृतीयः, तृतीयकोटिकर्मोपदो भवति। कथं? ऋवल् त्रिजचः इति एतेषां प्रथमा कोटिः। तेषाम् अण कर्मणुपदे तेषां तत्र अण् प्रत्ययः भवति। तेषां वादत्वात् प्रवादः। अणः अपवादः भवति क प्रत्ययः। उभयोः तृतीययोः युक्तः विप्रतिषेधातः तृतीययोः उभयोः तृतीययोः अत्र विप्रतिषेधः अत्र युक्तः अर्थात् अत्र णवुल् त्रिचः एतेषाम् अपवादः अण् प्रत्ययस्य च अपवादः अत्र क प्रत्ययः भवति। अतः अत्र उभयोः तृतीययोः विप्रतिषेधः अत्र वक्तुं शक्यते। अनुपपदस्य अवकाशः लिम्पति इति लिम्पः। पुनः अत्र उच्यते विप्रतिषेधस्य विषये तत्र भिन्नम् उदाहरणं प्रस्तौति। अनुपदस्य अवकाशः भवति लिम्पति इति लिम्पः। कर्मोपदस्य उदाहरणं वर्तते कुम्भकारः नगरकारः स एव इति भाष्यकारः प्रस्तौति। इह उभयं प्राप्नोति। कुड्यलेपः अत्र कुड्यं लिम्पति इति कुड्यलेपः अत्र भवति। अत्र क प्रत्ययः जायते अण् प्रत्ययः भवति। अत्र मकारस्य लोपे कृते सति गुणे च कुड्यलेपः इति भवति। कर्मोपदो भवति विप्रतिषेधे। भाष्यकारः कथयति अत्र विप्रतिषेधः यः भवता कथितः वर्तते सोऽपि शोभनः अस्ति। कथम्? अत्र उच्यते नैषयुक्तः विप्रतिषेधः अनुपपदः तृतीयः। अनुपदः यः वर्तते तत्र दृष्टान्तः स तृतीयानां तृतीयकोटौ वर्तते। णवुल् त्रिजचः इति तृतीयकोटि तेषां कः तेषाम् अपवादः कः भवति? कस्य अपवादः श प्रत्ययः भवति। स यथैव शः कं बाधते एवं कर्मोपदमपि बाधेत। अर्थात् श प्रत्ययः भवति। श प्रत्ययः यथा क प्रत्ययं बाधते एवमेव कर्मोपदम् अणमपि बाधेत। उभयोः बाधकं स्यात्। प्रश्नः भवति भवतु नाम बाधकः भविष्यति तर्हि का तर्हि गतिः भवति? अर्थात् तत् तेषां प्रयोगाणां सिद्धिः भवितुमर्हति न वा भवितुमर्हति, अथवा कस्य बाधनं स्यात् एतस्य वा अन्यस्य वा बाधनं स्यात् इति विषये अत्र भाष्यकारः कथयति मध्ये बाधाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इत्येवं शः कं बाधिष्यते कर्मोपदं न बाधिष्यते। अर्थात् पूर्वं तत्र क प्रत्ययानन्तरं श प्रत्ययः अनन्तरं कर्मोपदम् इति तत्र श प्रत्ययः वर्तते। तस्मात् पूर्वा विधिः भवति क प्रत्ययः। अत्र मध्ये पठितः यः अपवादः क प्रत्ययः स पूर्वान् विधीन् बाधन्ते। पूर्वान् विधीन् बाधन्ते अर्थात् तत्र क प्रत्ययस्य बाधनं करिष्यति श प्रत्ययः कर्मोपदं न बाधिष्यति तस्य अनन्तरम् अकथितत्वात्। एवं अनुपपदस्य अवकाशात् तत्र तृतीयम् उदाहरणम् अत्र प्रस्तौति विप्रतिषेधस्य। अनुपदस्य अवकाशः वर्तते सुग्लः सुम्लः इति। करोदस्य च स एव अर्थात् कुम्भकारः नगरकारः इति। उभयं प्राप्नोति। गोसन्दायः वडवा सन्दायः अत्र उभयोः प्राप्तिर्भवति। अर्थात् अण् प्रत्ययस्य प्राप्तिः भवति क प्रत्ययस्य प्राप्तिर्भवति। विप्रतिषेधः कर्मोपदः भवति इति विप्रतिषेधेन विप्रतिषेधः भाष्यकारेण कथितः वर्तते। तस्य विषये अत्र भाष्यकारः एतमपि विप्रतिषेधं खण्डयति। सः कथयति नैषयुक्तः विप्रतिषेधः। अयं विप्रतिषेधः समुचितः नास्ति। कथमिति चेत् अनुपपदः तृतीयानां तृतीयकोटौ वर्तते। सः कः णवुल् त्रिजचः एते तृतीयकोटौ वर्तन्ते एते प्रत्ययाः। एतेषाम् अपवादः भवति णव प्रत्ययः। तस्य अपवादः भवति क प्रत्ययः। स यथैव क प्रत्ययः णं प्रत्ययं बाधते एवं कर्मोपदमपि बाधेत इति
स्वरूपं वर्तते बाध्यबाधक भावस्य तदा प्रश्नः भवति भवतूनां बाधा एवं भूता स्यात् तर्हि का गतिः तर्हि गतिः स्यात् तत्र अर्थात् तत्र प्रयोगाणां सिद्धिः भवितुमर्हेत् न वा भवितुमर्हेत् इति विषये यदा प्रश्नः समजनि तदा भाष्यकारः कथयति पुरस्तादवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्येवम् अयं कहरणं बाधिष्यते कर्मोपदं न बाधिष्यते। पुरस्तात् अर्थात पूर्व पठिताः ये अपवादाः ते अनन्तरान् अव्यवहितान् विधीन् बाधन्ते नोत्तरान् अर्थात व्यवहितान् उत्तरान् विधीन् न बाधन्ते। एवं क प्रत्ययः न प्रत्ययस्य बाधनं करिष्यति कर्मोपदस्य अर्थात कर्मण्यण् इति सूत्रस्य आत्मनेपदि उपसर्गे क इत्यादि सूत्राणां बाधनं न करिष्यति इत्यर्थः एवं विचारः एतस्य सञ्जातः। अग्रे तत्र भाष्यकारः गण प्रत्यय विषये भिन्नं वार्तिकं प्रस्तौति। शीलिकामि भक्षाचरिभ्यो पूर्वपद प्रकृति स्वरत्वं च एतद्वार्तिकं काशिका ग्रंथे अपि अस्माभिः विचारितं वर्तते। तो शीलिकामि भक्षाचरिभ्यो ण वक्तव्यः पूर्वपद स्वरत्वं च वक्तव्यम्। अत्र शील धातोः प्रयोगः वर्तते मांसं शीलयति। अत्र क प्रत्यये सति मांसशीला इति पुंस्त्वे मांसशीला इति स्त्रीलिंगे अत्र अकारान्त अण प्रत्ययस्य अकारान्तत्वात् अण प्रत्ययान्तस्य अत्र अजाते तष्टाप् इति सूत्रेण अत्र टाप् प्रत्ययः भवति। यतोहि अण प्रत्ययः स्यात् चेत् तर्हि अत्र ङीप् प्रत्ययः स्यात् टिट्टः इति सूत्रेण। अतएव अत्र स्त्रीलिङ्गस्य प्रयोगः दर्शितः भाष्यकारेण। एवं कामधातोः मांसं कामयति मांसकाम स्त्रीत्वे मांसकामा मांसं भक्षयति मांसभक्षः अण प्रत्यये सति अथ च तत्र ण प्रत्यये सति एवं अत्र स्त्रीत्वे अत्र मांसभक्षा इति भवति। एवमेव तत्र आङ्पूर्वक चर धातु कल्याणं चरति कल्याणम् आचरति आङ्पूर्वक चर धातु चरकति भक्षणे अत्र आचरणे अर्थे भवति आङ्पूर्वक चर धातु कल्याणम् आचरति कल्याणाचारः अत्र णो प्रत्ययः अतुब्धा इति वृद्धिर्भवति तेन कल्याणाचारः इति जायते। स्त्रीत्वविवक्षायां टापि सति कल्याणाचारः इति भवति। एवं अत्र विचारः एतस्य वार्तिकस्य वर्तते। अग्रे तत्र अपरमपि वार्तिकं वर्तते न्यूनपूर्वकं तत्र ईक्षिक्षमिभ्यां च ईक्षधातुः क्षमधातुः एताभ्यामपि धातुभ्याम् अत्र ण प्रत्ययः भवति। सुखं प्रतीक्षते इति सुखप्रतीक्षः सुखप्रतीक्षा अत्र अण प्रत्ययान्तः वर्तते। पुल्लिङ्गे सुखप्रतीक्षः इति स्त्रीलिङ्गे सुखप्रतीक्षा इति। एवं कल्याणं क्षमते अत्रापि ण प्रत्यये सति कल्याणक्षमः अत्रैव स्त्रीत्वविवक्षायां कल्याणक्षमा इति। अत्र प्रश्नः भवति अत्र ण प्रत्ययः यः उक्तः वर्तते सः अत्र स्वयमेव स्यात् अर्थात् शीलिकामि भक्षाचरिभ्यो ण इति सूत्रेण ण प्रत्ययः क्रियते तो केवलं ण प्रत्ययः इत्येव स्यात्। अत्र अथवा अत्र किमर्थम् एतस्य वार्तिकस्य अत्र आवश्यकता वर्तते। उच्यते पूर्वपद प्रकृतिस्वरत्वं वक्ष्यामि ईकारश्च मा भूत् इति। अर्थात् अत्र पूर्वप्रति स्वर विधानार्थम् एतत् अतिरिक्ततया उक्तं वर्तते। ईकारश्च मा भूत् अत्र ईकारश्च मा भूत् इति कृत्वा अतो णो कृतः वर्तते। ण अत्र यः वर्तते तेन अत्र कश्चन दोषः न जायते इति तात्पर्यम् एतस्य। ईकारः नाम ईकारश्च मा भूत् इत्यस्य तात्पर्यम् अत्र अण प्रत्ययः स्यात्। तर्हि अत्र स्त्रीत्वविवक्षाम् अत्र ङीप् स्यात्। ईकारस्य अर्थात् ङीप् इत्यस्य विधानं तत्र न स्यात्। यदा अत्र मांसशीलः मांसशीला इति वर्तते
चेत अण् प्रस्यात् मांसशीला इति तुस्ते तु स्यादेव, किन्तु स्त्रीत्वविवक्षया मांसशीली इति स्यात्, मांसकामी इति स्यात्, मांसभक्षी इति स्यात्, कल्याणाचारी इति स्यात्। एवं रूपेण ईकारस्य विधान, ईकारस्य नाम ङी प्रत्ययस्य विधानं स्यात्। अतः अत्र पूर्वपदे सुरत् विधानार्थम् अथ च ङीपः बाधनार्थम् अत्र णौ प्रत्ययस्य विधानं कृतम्। अन्यानि कार्याणि तत्र भवन्त्येव। उच्यते नैतत् अस्ति प्रयोजन, एतत् प्रयोजनं न भवति। यः यो मांसं भक्षति मान्त तस्य भक्षो भवति, या मांसं भक्षयति तस्य भक्षः अपि मांसं भवति। तत्र योऽसौ भक्षयेत् अच्, तत्र योऽसौ भक्षयते, योऽसौ तत्र भक्षयति इति भक्षः, मांसं भक्षः अस्य इति मांसभक्षः, मांसभक्षः एवं रूपेण प्रयोगस्य स्यात्। पुनः विचारयन्तु, अत्र णौ प्रत्ययस्य विधानस्य आवश्यकता न वर्तते। कथमिति चेत् भक्षयेति इति भक्षः, अर्थात् भक्षः भक्षयति इति भक्षः, अत्र अच् प्रत्ययः। मांसं भक्षः यस् इति मांसभक्षः पुल्लिंगे, स्त्रीलिंगे मांसभक्षः इति भवति। एवं मांसभक्षः, मांसशीलः, मांसकामः एते प्रयोगः स्वयमेव स्युः। एवमेव तत्र प्रतीक्षते इति प्रतीक्षः, क्षमते इति क्षमः, सुखं प्रतीक्षः यस्य, कल्याणं क्षमः यस्य एवं रूपेण सर्वत्र बहुव्रीहि सति प्रयोगद्वयस्य स्वयमेव तत्र स्थितिः स्यात्। किमर्थम् एतद्वार्तिकद्वयम् इति विषये तत्र भाष्यकारः कथयति। अर्थात् अनयोः वार्तिकयोः आवश्यकता नास्ति, यत् प्रयोजनम् एतयोः वार्तिकयोः भवता कथितं तत्र तर्कसङ्गतं नास्ति इति। एवमपि अग्रे कथयति नैतदस्ति प्रयोजनं यो हि मांसं भक्षेत् मांसं तस्य भक्षो भवति, तत्र योऽसौ भक्षयते अच् तदन्तेन बहुव्रीहि इति भाष्यकारेण साधितम्। अत्र कैयटः एतस्य विषये किमपि दृढतया व्याख्याति। रजण्यन्तानाम् इत्येतत्तु मुनित्रयस्य मते नास्ति। अर्थात् तत्र इकारान्त धातोः अच् प्रत्ययः, अण्यन्त तत्र रजण्यन्तानाम् इकारान्त धातोः अच् प्रत्ययः ण्यन्त प्रत्ययः एतेषां तत्र मुनित्रये मते विधानं नास्ति। कल्प्यादिभ्यः प्रतिषेध एव अत्र वर्तते, कल्प्यादिभ्यः अत्र प्रतिषेधः एव वर्तते। ननु च बहुव्रीह्यौ सति बहवः भक्षः अस्य स बहुभक्षः इत्यत्र बहोर्नयवदुत्तरपदभूमित्यन्तोदात्तत्वं प्राप्नोति, पूर्वपदे सुरत्वं च न सिद्ध्यति इति प्रश्नः। उच्यते नैषदोषः भक्षणं भक्षः बहुषु भक्षः अस्य इत्यं वधिकरण बहुव्रीहि तत्र करिष्यते। तत्र उत्तरपदस्य भूभावात् अत्र बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रेण अत्र प्रकृतिस्वरः एव स्यात्। अत्र तत्र तस्य उत्तरपदान्तो दातृत्वम् अत्र न भवेत् इति कैयटः तं विषयं साधितवान्। अत्र भाष्यकारः अग्रे अपि विचारयति। आतो एवं तर्हि सिद्धे सति यत अत्र तत्र कर्मोपदं मत्पात्र न प्रत्ययं शास्ति तद् ज्ञापिति आचार्यः समाने अर्थे केवलं विग्रहवेवात् यत्र कर्मोपदश्च प्राप्नोति बहुव्रीहिश्च कर्मोपदस्तत्र भवति इति। अर्थात् तत्र ज्ञापनं क्रियते। यत्र कर्मोपदं न शास्ति सूत्र तत्र ग्रन्थकारः कात्यायनः तत्र आचार्यः एवं ज्ञापयति समाने अर्थे केवलं विग्रहभेदात् यत्र कर्मोपदश्च प्राप्नोति बहुव्रीहिश्च प्राप्नोति। अर्थात् कर्मोपदे अत्र अण् प्रत्ययस्य प्राप्तिर्भवति, बहुव्रीहि
समासस्य प्राप्तिः भवति। तत्र कर्मोपदः तत्र भवति। तत्र कर्मोपदः अर्थात तत्र कर्मोपदमादाय यत्र अण् प्रत्ययस्य क प्रत्ययस्य वा यद्विधानं वर्तते तदेव भवति। प्रश्नः भवति किम् एतस्य ज्ञापने प्रयोजनं कथमत्र ज्ञापनस्य प्रयोजनं किं वर्तते? काण्डलाभः इति वर्तते। काण्डानि लाभः अस्य इति बहुव्रीहि न भवति, किन्तु प्रयोगः काण्डलाभः इति भवति। अतः अत्र काण्डानि लाभः अस्य इति बहुव्रीहेः अत्र असत्वात् अत्र लुनाति इति लाभः एव रूपेण प्रयोगं न कृत्वा काण्डानि लुनाति इति कृत्वा अत्र अण् प्रत्यये सति अत्र एवं भूतः प्रयोगः अत्र सिद्ध्यते। भवति बहुव्रीहिरपि मांसो कामो अस्य मांसकामः मांसकामुकः इति वा अत्रापि बहुव्रीहिः अपि भवति। उच्यते न तु इदं भवति अम्भः अभिगमः अस्याः अम्भोऽभिगमः इति, किन्तु इदं न भवति। अम्भः अधिगमः अस्य अस्याः इति अम्भोऽधिगमः इति एवं भूतः प्रयोगः न भवति। किं तर्हि भवति? अम्भोऽभिगामी इति स्यात्। अर्थात् अत्र सुप्रजातोर्निस्ताच्छेल्ये इसु तत्र णिनि प्रत्ययः स्यात्। काण्डलाभेऽपि च विग्रहाभावात् न ज्ञापकस्य प्रयोजनं भवति। न चैषोऽस्ति विग्रहः काण्डानि लाभो अस्य इति। एतद् विग्रहः अपि न भवति। काण्डानि लुनाति इत्येव विग्रहं मत्वा अत्र कार्यं क्रियते इत्यर्थः। एवं भूतः अत्र सम्यक् विचारः भाष्यकारेण कृतः वर्तते। तदेव अत्र कैयटोऽपि अत्र काण्डानि लाभो अस्य विग्रहः न भवति इति विषये कथ्यते। काण्डान् लुनाति प्रकृत्यर्थ विवक्षायाम् अभावात् णिचः लूयते इति लवः काण्डानि लवः इति विग्रहेण भाव्यम् इत्यपि कस्यचिन् उत्तरं वर्तते, किन्तु तेन काण्डलाभः इति स्वरूपं तस्य न स्यात्, ततः एतत् उचितं नास्ति। मन्ये अत्र काण्डान् लुनाति इत्येव विग्रहः शोभनः वर्तते तस्य कृते, अथ च अण् प्रत्ययः। अग्रे तत्र वार्तिकं वर्तते अन्नादायेति कृतां व्यत्ययः छन्दसि, अर्थात अन्नान् आददाति। अन्नानि आददाति इति विग्रहे अत्र अण् प्रत्यये आत्मनेपदि कृते युगागमे सति अन्नादायः इति रूपं जायते। तो अन्नादाय इति च कृतां व्यत्ययः छन्दसि दृष्टः। अत्र छन्दसि तत्र कृताम् अर्थात् कृत प्रत्ययानाम् अत्र व्यत्ययः वैपरीत्यम् अत्र भवति। कथम् अन्नादायान्न पतये च आहुतिम् अन्नादां कृत्वा इति अत्र मन्त्रविशेषे तत्र अन्नादायान्न पतये एवम् आहुति मन्नादां कृत्वा अत्र वर्तते। तेन अत्र प्रत्ययः अर्थात् अत्र अन्नमति इति अणः प्रसंगे अत्र अच प्रत्ययः कृतः वर्तते। प्रत्ययः इति तेन अन्न आदाय इत्येव अवग्रहः तत्र उपपद्यते इति कैयटः अपि एतस्य व्याख्यानं कृतवान्। अग्रे तत्र सूत्रं वर्तते आतो नुपसर्गे कः। सर्वे जानन्ति एव एतत् सूत्रं तत्र कर्मण्यण् इति सूत्रस्य अपवादसूत्रं वर्तते। कर्मण्यण् इति सूत्रस्य अनन्तरं वावा मच् इति सूत्रं वर्तते। यश्च हुञ् धातोः वेञ् धातोः माङ् धातोः एतेभ्यः धातुभ्यः कर्मपदे अण् प्रत्ययस्य विधानं भवति। तेन स्वर्गपायः तन्तुवायः धान्यमायः इति एतानि प्रयोगाः एतानि उदाहरणानि तत्र दत्तानि सन्ति। अनयोः अपवादत्वेन अत्र उक्तं सूत्रं वर्तते आतो नुपसर्गे कः। अकारान्ताः ये धातवः सन्ति ते च धातवः यदा अनुपसर्गः अर्थात् कश्चन उपसर्गः उपदत्वेन तत्र नास्ति, अपि तु कर्म उपदत्वेन वर्तते। एवं भूतात् आकारान्तात् धातोः क प्रत्ययस्य विधानं कर्तव्यं भवति। अयं क प्रत्ययः अण् प्रत्ययस्य अपवादः वर्तते। यथा गां ददाति गोदः, कम्बलं ददाति कम्बलदः, पार्ष्णिं ददाति पार्ष्णिं पार्ष्णात् त्रायते इति पार्ष्णित्रम्, अङ्गुलेभ्यः त्रायते इति अङ्गुलित्रम् एवं रूपेण अत्र एते प्रयोगाः अत्र दत्ताः सन्ति। सर्वत्र क प्रत्ययस्य विधानं भवति।
अनुपसर्गे इति कथनं किमर्थं वर्तते गोसन्दाय अत्र कर्मणि पदं वर्तते किन्तु असम् इति उपसर्गं वर्तते इति कृत्वा अत्र अण् प्रत्ययः भवति क प्रत्ययः न भवति तेन गोसन्दायः वडवासन्दायः इत्येते प्रयोगाः अत्र दर्शिताः वर्तन्ते। एवं भूतः विचारः काशिकाग्रन्थे एतस्मिन् सूत्रे वर्तते। भाष्यकारः अपि अत्र भूयान् विचारं कृतवान् एतस्मिन् सूत्रविषये किञ्चित् अत्र विचारयामः। भाष्यकारः अत्र कथयति कविधौ सर्वत्र प्रसारणेभ्यो डः कविधौ सर्वत्र अत्र प्रसारणेभ्यः ड प्रत्ययः भवति। अत्र तेन यथा अत्र ब्रह्मज्यः इति तत्र प्रयोगः वर्तते ब्रह्मो जिनाति इति ब्रह्मज्यः अत्र यद्यपि अत्र ड प्रत्ययस्य विधानं भवति यद्यपि क प्रत्ययस्य विधानम् अत्र करणीयम्। किमुच्यते सर्वत्रेति अत्र सर्वत्र कथनस्य कः आशयः सर्वत्र कथनं किमर्थमत्र वदति सर्वत्यस्य तत्र इत्यस्य तत्र तात्पर्यं किं वर्तते अथवा कमात्रे यत्र यत्र क प्रत्ययः सर्वत्र ड प्रत्ययः भवति प्रसारणेभ्यः उच्यते अन्यत्रापि भवति न अवश्यं यैव अत्रैव स्यात् अन्यत्र न स्यात् एवं नास्ति। तर्हि प्रश्नः भवति क्व अन्यत्र क प्रत्ययस्य स्थाने तत्र ड प्रत्ययस्य प्राप्तिः वर्तते यथा आफः गृह्णः आफयति इति आफः प्रह्वयते इति प्रह्वः एवं रूपेण अत्र चिन्तनं वर्तते। के हि सम्प्रसारणं प्रसंज्ञा के हि सति सम्प्रसारणं प्रसज्ये सम्प्रसारणे कृते सम्प्रसारणे स पूर्वत्वे उङ्गादेशः आहुव इत्येतद् रूपं प्रसज्येत उच्यते और क प्रत्ययः अत्र स्यात्। तर्हि किं भवेत् क प्रत्ययः चेत् स्यात् तत्र सम्प्रसारणं स्यात्। यदा सम्प्रसारणं स्यात् तदा होय इत्यत्र वा इत्यस्य उ इति जाते पूर्वरूपे कृते तत्र हु इति भवेत्। सम्प्रसारण के सम्प्रसारणे पूर्वत्वे अत्र उवगादेशः स्यात् तेन आहुवः इति रूपं स्यात् आह्वायः इति रूपं न स्यात्। एवं प्रभुवः इति रूपं न स्यात् प्राहुवः इति रूपं स्यात् तो आहुवः इत्येतद् रूपं प्रसज्येत इति कथनं वर्तते। तर्हि प्रश्नः भवति तर्हि एवं भूतः यः विचारः भवता कृतः वर्तते स विचारः अत्र स्वीकरणीयो वा स तर्हि वक्तव्या उच्यते न वक्तव्या। अस्त्वत्र सम्प्रसारणं सम्प्रसारणे कृते आकारलोपः सम्प्रसारणे कृते तत्र आकारलोपः भविष्यति तस्य स्थानवात् ओमगादेशः न भविष्यति पूर्वत्वे कृते प्राप्नोति एवं तर्हि इदं सम्प्रदार्यम् आकारलोपः क्रियतां पूर्वत्वं वा अत्र पूर्वरूपं पूर्वं करणीयं वा आकारलोपः वा पूर्वं करणीयः वा किमत्र कर्तव्यम् उच्यते परत्वात् आकारलोपः अत्र करणीयः। ह्वे इत्यत्र आत्ते सति तत्र आकारलोपः इति भवति उच्यते न सिद्ध्यति कथम् अन्तरङ्गत्वात् पूर्वत्वं प्राप्नोति यतः हि सम्प्रसारणे कृते अत्र सम्प्रसारणाच्च इति सूत्रेण पूर्वरूपं भवति सम्प्रसारणपूर्वरूपं भवति इति कृत्वा पूर्वरूपस्य प्राप्ति पूर्वं भवति। एवं तर्हि वारणादाङ्गं बलीयः इति आकारलोपः भविष्यति तत्र तत्र वारणात् वर्णसम्बन्धि कार्यापेक्षात् अंगसम्बन्धि यत् कार्यं वर्तते तत्र बलवत् भवति इति कृत्वा अत्र आकारलोपस्य प्राप्तिः भविष्यति इति चिन्तितं वर्तते। तत्रापि अत्र विचारः भवति इदं तर्हि अत्र यः सम्प्रदार्यम् अत्र एवं विचारणीयं वर्तते आकारलोपः क्रियतां सम्प्रसारणं वा पूर्वं क्रियतां किमत्र कर्तव्यम् उच्यते परत्वात् आकारलोपः करणीयः तदा उच्यते भवान् परत्वात् इति उच्यते सम्प्रसारणं तु नित्यं वर्तते कृतेपि आकारलोप प्राप्नोति अकृतेपि आकारलोपं प्राप्नोति उच्यते आकारलोपोपि नित्यः कृतेपि सम्प्रसारणे प्राप्नोति अकृतेपि तावत् उच्यते आकारलोपः नित्यः नास्ति अनित्यः वर्तते। कथम् अनित्यः आकारलोपः
नहि कृते संप्रसारणे संप्रसारणे कृते से संप्रसारणे से पूर्वरूपत्वात् अत्र आकार लोकस्य प्राप्तिरेव नास्ति। अंतरंगम ही पूर्वरूपत्व अंतरंगम ही पूर्वत्वं बाधते अतः अंतरंगत्वात् पूर्वत्वस्य बाधकं भवति। एवं अत्र चिन्तनं वर्तते। एतस्मिन् विषये भूयान् विचारः तत्र श्वः एतस्मिन् विषये पुनः अग्रे वयं विचारं कुर्मः। अद्य अत्रैव विलम्बते। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।